समर्पयामि बालब्रह्मेश्वरस्वामिने नमः। स्नानौ ओम आपोहिष्ठामयो भवस्थान ऊर्जे ददादन महेरण यजक्षसे यो वश्यवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मारङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथा जनः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च बालब्रह्मेश्वरस्वामिने नमः। शुद्धोदकस्नानमहं करिष्ये। ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः सिंहाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वदाय च दूरे वदाय च नमः हन्द्रे च हनीयसे च नमः रक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्त्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च तरणाय च नमः आतार्याय च लाध्याय च नमः